नमो नमः। अधुना वरिष्ठोपाध्याय कक्षायाः ज्योतिष अवकहडा चक्रम नामक पुस्तकस्य अध्यापनं प्रचलति। तस्मात् पुस्तकात् पूर्वं राशीनां ग्रहाणां च परिचयं प्राप्तम्। अद्य मासानां परिचयं सर्वे छात्रछात्राश्च प्राप्नुवन्ति। अस्माकं लोके शास्त्रे च 12 मासाः भवन्ति। के मासा? मधुस्तथा माधवसंज्ञकश्च शुक्रः शुचिश्चाथ नभो नभस्य तथेष ऊर्जश्च सहासहस्य तपस्तपस्यश्च तथा क्रमेण। एते 12 मासाः भवन्ति। सर्वप्रथमः मधुमासः, तत्पश्चात् माधव मासः, तत्पश्चात् शुक्रः, शुचिः, नभः, नभस्यः, ईशः, ऊर्जः, सः, सहस्य, तपः, तपस्य इति 12 मासाः। लोके ये मासाः प्रचलन्ति तेषां नामानि मधुमासः चैत्रमासः, माधवमासः वैशाखमासः भवति, शुक्रमासः ज्येष्ठमासः, शुचिमासः आषाढ़, नभो मासः श्रावणमासः, नभस् मासः भाद्रपद मासः भवति, ईशः मासः आश्विन मासः भवति, ऊर्जः कार्तिक मासः, सः मार्गशीर्ष मासः, सहस पौष मासः, तपस् माघ मासः, तपस्य फाल्गुन मासः। ये क्रमशः लौकिक मासाः संस्कृते मासाः भवन्ति, किन्तु लौकिक मासाः चैत्र वैशाख, चैत्रः वैशाखः ज्येष्ठः आषाढ़ः श्रावणः भाद्रपदः आश्विन कार्तिकः मार्गशीर्षः पौषः माघः फाल्गुनश्च। एते 12 मासाः भवन्ति क्रमेण। तत्पश्चात् एकस्मिन् मासे 2 पक्षौ स्तः। श्लोकः वर्तते पूर्वापरं मासदलं पक्षौ नीलशिताभिदौ आदौ शुक्लः प्रवक्तव्यः केचित् कृष्णोऽपि मासके। एकस्मिन् मासे 2 पक्षौ। केचन विद्वांसः कृष्णपक्षे पूर्वं मन्यन्ते, किन्तु केचन विद्वांसः शुक्लपक्षे पूर्वं मन्यन्ते। तर्हि मासारम्भः कृष्णपक्षात् भवति अथवा शुक्लपक्षात् इति ज्ञानं करिष्यामः। तर्हि श्लोकः अस्ति विन्ध्योत्तर भागे कृष्णप्रतिपत्तो मासारम्भः विन्ध्य दक्षिण भागे शुक्लप्रतिपत्तो मासारम्भः। अर्थात विन्ध्याचल पर्वतस्य उत्तरभागे, विन्ध्याचल पर्वतस्य उत्तरभागे ये जनाः ये प्रदेशाः सन्ति ते कृष्ण पक्ष
कृष्णपक्षस्य प्रतिपत्तिथितः मासारंभः कथ्यन्ते। किंतु विंध्याचलपर्वतस्य दक्षिणभागे ये प्रदेशाः जनाः सन्ति ते शुक्लपक्षस्य प्रतिपत्तिथितः मासारंभः कथ्यन्ते। पृथक पृथक व्यवस्था अस्ति। तत्पश्चात ऋतु परिभाषा, अर्थात कति ऋतवः भवन्ति तर्हि षड् ऋतवः भवन्ति। श्लोकः अस्ति मृगादिराशिद्वयभानुयोगात् षडर्तवः स्युः शिशिरो वसन्तः ग्रीष्मश्च वर्षा च शरच्च तद्वत् हेमन्तनामा कथितोऽत्र षष्ठः। अर्थात सूर्यस्य मकर राशितः आरभ्य राशिद्वयस्य भोगकालः एकस्य ऋतोः कालः भवति। अर्थात सूर्यस्य मकर कुंभयो स्थितिकाले शिशिरः ऋतु भवति। तेनैव प्रकारेण मीनमेषयो सूर्यस्य मीनमेषयो स्थितिकाले वसन्तः ऋतु भवति। तत्पश्चात वृषमिथुनयोः सूर्यस्य स्थितिकाले ग्रीष्म ऋतु भवति। कर्कसिंहयोः सूर्यस्य स्थितिकाले वर्षा ऋतु भवति। कन्यातुलयोः स्थितिकाले शरद ऋतु भवति। वृश्चिक धन्वोः सूर्यस्य यदा स्थितिकाला भवति तदा हेमंत ऋतु भवति। इति षड् ऋतवः भवन्ति। ततः परम् अद्य एकं महत्वपूर्णं विषयं छात्राणां कृते वर्तते। यदि कोऽपि छात्रः यस्मिन् जन्मपत्रौ सरस्वती योगः यदि भवति तर्हि एव स पठने पाठने विद्वान् अथवा विद्वांसः भवति। तदा ज्योतिषशास्त्रे अनेके योगाः सन्ति। प्रतिदिनम् अहम् एकं योगं पाठयिष्यामि। तर्हि अद्य सरस्वती योगस्योपरि चर्चां विधास्यामि। तर्हि एका लग्नकुंडली अर्थात कालपुरुषस्य लग्नकुंडली वर्तते। संख्या लग्ने संख्या अत्र तु मेष राशि वर्तते। कालपुरुषस्य कुंडल्यां केवलं मेष राशितः आरभ्य एव भावाः सन्ति। तर्हि जन्म लग्नकुंडल्याम् अयं भावः प्रथमः भावः लग्नः, द्वितीय भावः, तृतीय भावः, चतुर्थ भावः, पंच भावः, षष्ठ भावः, सप्तम भावः, अष्ट भावः, नव भावः, दशम भावः, एकादश भावः एवं च द्वादश भावः। लग्नकुंडल्यां चंद्रकुंडल्यां च द्वादश भावाः भवन्ति। तेषां भावानां पृथक पृथक फलम् अस्ति। अत्र तु अहं केवलं सरस्वती योगस्योपरि चर्चां करिष्यामि। यदि अत्र संख्या का अपि संख्या स्यात् किंतु नैव विचारणीया। यस्य लग्ने यदि वृषभ लग्नः तर्हि द्विसंख्या,
यदि मिथुन लग्ना तर्हि त्रिसंख्या। तो लग्नानां पृथक् पृथक् 12 लग्नाः भवन्ति। तर्हि तु अत्र कालपुरुषस्य लग्नकुण्डली वर्तते। केनापि कुण्डल्यां यदि गुरुः बुधः शुक्रश्च, गुरुः बुधः शुक्रश्च केंद्रे अर्थात प्रथम भावे, चतुर्थ भावे, सप्तम भावे और दशम भावे च एवंच त्रिकोण स्थाने, त्रिकोण स्थान पंचम भावः नवम भावः च त्रिकोण भवति। तर्हि त्रिकोण स्थाने पंचम भावे नवम भावे च यदि गुरुः बुधः शुक्रः एतात्रयः ग्रहाः भवन्ति तदा सरस्वती योगः भवति। यदि कोऽपि जातकः सरस्वती योगस्य जन्म गृहीतवान् तर्हि स विद्वान्, विद्यावान्, गुणवान्, शीलवान् एवं च श्रेष्ठः भवति। किंतु गुरुग्रह स्वराशौ, गुरुग्रहस्य स्वराशि धनु मीन राशि अथवा उच्च राशौ, गुरुराशेः उच्च राशि कर्क राशि भवति। यदि गुरु स्वराशौ अथवा उच्च राशौ भवति एवं च त्रयाणां ग्रहाणां डिग्री अपि उचिता भवितव्या तर्हि एव एषः योगः भवति। यदि गुरु स्वराशौ अथवा उच्च राशौ नैव आयाति अथवा तस्य गृहस्य बुध गुरु शुक्र ग्रहाणां डिग्री अपि न्यूना स्यात् तर्हि अपि अयं योगः नैव भविष्यति। सरस्वती योगे स्वयं छात्राः ज्ञानं करिष्यन्ति। यदि केंद्र स्थाने 1, 4, 7, 10 इन स्थानों पर अथवा त्रिकोण पंचम और नवम इन स्थानों पर किसी भी छात्र छात्रा के या किसी भी जातक के गुरु बुध और शुक्र स्वराशि किंतु गुरु अपनी राशि में होना चाहिए और उनकी डिग्री भी अर्थात 18 डिग्री से ऊपर यदि ग्रह हैं तो ही ये योग फलीभूत होगा। द्वितीय भाव भी इसमें बृहत्पराशर ओरा शास्त्र में लिखा है कि द्वितीय भाव में भी अगर इनमें से कोई भी ग्रह है तीनों ग्रहों में से तो सरस्वती योग निर्माण होता है। इस योग में जन्मे जातक विद्वान, विद्यावान और बुद्धिमान और धन संपत्ति धनवान होते हैं। आज के लिए बस इतना ही। ओम।